क्षेमस्थैर्य विजय वीर्य अभय आयुरारोग्य ऐश्वर्य अभिवृद्ध्यर्थम धर्मार्थ काम्यमोक्ष चतुर्विध फलपुरुषार्थ सिद्ध्यर्थम मनोवांछता फलसिद्ध्यर्थम राजद्वारे सर्वकार्य अनुकूलता सिद्ध्यर्थम आरोग्य दृढ़गात्र वज्रशरीराभिवृद्ध्यर्थम लोकक्षेमार्थम श्री पद्मावती श्रीनिवास कृपाकटाक्ष सिद्ध्यर्थम कल्याण महोत्सवम आचार्य मुखेन अद्य करिष्ये सर्वं श्री वेंकटेशार्पणमस्तु गोविंदा। ओम नमो भगवत्यै सर्वाभरणभूषितायै नमो नमः। శుభోదయం. శుభాన్ని అందించేటువంటి శ్రీ శోభకృనామ సంవత్సరం ఉత్తరాయణం, శిశిర ఋతువు, ఫాల్గుణ మాసం, కృష్ణపక్షంతో కూడినటువంటి చక్కని పంచమీ తిథిపూర్వకంగా సాగుతున్నటువంటి అందమైనటువంటి శనివారం నాడు అదిగో అత్యద్భుతమైనటువంటి ఆభరణ విశేషాలతో సప్తగిరి సుందర సార్వభౌముడు తమ యొక్క ఎడమ భాగంలో ప్రకాశిస్తూ ఉండగా మాతృమూర్తి పద్మావతీదేవి తమ యొక్క గర్భాలయ సమీపంలోని కళ్యాణ మండపంలో తమ నిత్య కళ్యాణ విశేషాన్ని చక్కగా నిర్వహించుకుంటూ ఉండేటువంటి భవ్యమైనటువంటి దివ్యమైనటువంటి క్షణాలు. పితామహ మహాప్రీతాం నిత్యతృప్తాం హరిప్రియాం నిత్యం కారుణ్యలలితాం కస్తూరీలేపితాంగికం. చాలా చక్కగా అద్భుతమైనటువంటి అమ్మవారి యొక్క స్వభావం గుణాలను పెద్దలు కీర్తిస్తూ అంటారు. ఆమె హరిప్రియురాలు, సాక్షాత్తు శ్రీహరి హరిర్హరతి పాపాని అని ఆయన యొక్క సహజ స్వభావాన్ని పెద్దలు చెబుతారు. సమస్తమైనటువంటి పాపాలను హరించేటువంటి వాడు హరి. ఆ పాపాలను హరించడం అనే దానికే మరొక పేరు వెంకటుడు అని. ఇక్కడ వేం అంటే పాపాలు, కట అంటే దాన్ని నశింపజేసేవాడు. అటువంటి స్వామికి అత్యంత ప్రియురాలైనటువంటిది ఆమె కాబట్టే హరిప్రియ అని చెప్పబడుతుంది. అటువంటి హరిప్రియ ఆ భగవంతుడు ఎలాంటి వాడో పరమాత్మ. ఇక్కడ పరమాత్మ ఎప్పుడూ నిత్యతృప్తుడు. అందుకనే అమ్మవారు కూడా ఆయనకు కంటే భిన్నం కాదు కాబట్టి పరమాత్మ కంటే భిన్నం కాదు ఆమె, పరమాత్మకు అభిన్నం అమ్మవారు. అందుకనే ఆయనలో ఉన్నటువంటిదే ఆమెలో కనబడుతుంది. నిత్యతృప్తుడు ఆయన, ఆమె కూడా నిత్యతృప్త. అంటే ఏ విధమైన వస్తువులు, సంభారాలు లేదా ప్రపంచంలో మనం చూచేటువంటి పదార్థాలు ఏవీ లేకపోయినా వాటి వల్ల అన్నిటి వల్ల కలిగేటువంటి జీవితాన్ని బాగా అనుభవించిన వారికి కలిగేటువంటి ఒక భావం తృప్తి. అటువంటి తృప్తి అనేది ఆమెకు శాశ్వతంగా ఉన్నటువంటిది పరమాత్మలో. అటువంటి శాశ్వతమైనటువంటి భావం నిత్యతృప్తత్వం. అటువంటి నిత్యతృప్తత్వం కలిగినటువంటిది కాబట్టి నిత్యతృప్త అని అమ్మవారిని కీర్తిస్తారు. ఓం నిత్యతృప్తాయై నమో నమః అని ఎప్పుడు ఏ విధమైన కొరత లేకుండా పరమశాంతిగా తృప్తిగా ఉండేటువంటి స్వభావంతో ఉన్నటువంటి మహాత్మురాలు సాక్షాత్తు బ్రహ్మగారు విశ్వాన్ని సృష్టించిన బ్రహ్మగారికి కూడా మహాప్రీతిని, సంతోషాన్ని కలిగించేటువంటి అద్భుతమైన స్వరూపంతో ప్రకాశిస్తున్న తల్లి. అదిగో కారుణ్యమూర్తి అయినటువంటి తల్లి తాను స్వయంగా వధువుగా కస్తూరి ధరించి అనుగ్రహిస్తున్నారు. పద్మావతీ రమణ గోవింద గో.
पुनः पवित्रेण विचर्षणिः यप्पोतास पुनातु मा पुनन्तु मा देवजनाः पुनन्तु मनबोधिजा पुनन्तु विश्व आजवः जातवेदः पवित्रवत् पवित्रेण पुनाहि मा शुक्रेण देवदेज्यते अग्ने कृत्वा क्रतो गुम्रनो यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मतेन पुनीमहे उभाभ्या अन्देव सवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै बह्वीस्तलवो वेतपृष्ठाः प्रजापटन्तस्तधामाज्येषु वयक्यस्यामपतयोरगीणां वैश्वानरो हत्यभिर्मा पुनातु पातः प्राणेने शिरोमयो भूः या वा पृथिवीपकसापयोभिः ऋतावरीयज्ञिजे मा पुनीतां विगद्भिः सवितस्त्रिभिः परिशिष्टैर्देवमन्वभिः अग्ने दक्षैः पुनाहि मा येन देवा अपुनता येनापो दिव्यङ्गसः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति त्रिभिः संभृतकुमरसं सर्वकुंसपूतमस्नाति पतितं मातरिस्वना पावमानीर्यो अध्येति त्रिभिः संभृतकुमरसं तस्मै सरस्वती दुहे क्षीरको सर्पिर्मधूदकं पावमानी स्वस्त्यजनीः सुदुघाहि पगस्वतीः त्रिभिः संभृतो रसः ब्राह्मणेष्वमृतको हितं पावमानीर्तिसन्तुनः यमल्लकमथो अमुं कामान् समर्थयन्तुनः देवीर्देवैः समाभृताः पावमानी स्वस्त्यजनीः सुदुघाहि घृतश्च्युतः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतको हितं येन देवाः पवित्रेण आत्मानं पुनदे सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोत्यामकं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे इन्द्रस्तु नीति सह मा पुनातु सोमस्वस्यावरुणः समीच्या यमो राजा प्रवणाभिः पुनातु मा जातवेदामोर्जगञ्च पुनातु भूर्भुवः सुवः तत्संयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतगे दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं सन्नो अस्तु द्विपदे सञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः।
प्राचीनभगं समिति प्राचीनाभगं करोति देव मनुष्या इति देवा मनुष्याः दिशः वीति अभजन्ता प्राचीं देवाः दक्षिणा पितरः उदीति मनुष्याः उदीति यदे प्राचीनभगं समिति प्राचीनाभगं करोति देवलोकमिति देवालोकम् एव तदे यजमानः उपावर्तत इत्युपावर्तते परिधि स्वेति अन्तर्हित इत्यन्तः हितः हि देवलोक इति देवालोकः मनुष्यलोकादिति मनुष्यालोकात् न अस्मात् लोकात् स्वेतव्यमिति सोयतव्यम् इव इति आहोकः हि तत् वेद इति अमुस्मिन् लोके अस्ति वाहनावः इति दिक्षो अधिकासान् करोति अभिजित्या इत्यभिजित्यैः केशस्मश्रुति केशस्मश्रुपतेः नखानि नीतिः मृदा वै एषा त्वमेध्यायते स्मश्रुति केशस्मश्रुमृतामेवात्मजम् अमेध्याम् अपहत्येत्यपहत्या यज्ञयः भूत्वा मेधम् उपेति एते अङ्गिरसः स्वर्गमिति स्वाहागालोकायन्तः अप्सिच्च पुरुषो दीक्षा तपसि इति दीक्षा तपसि प्रेति अवेशगन् अप्सिच्च पुरुषो साधि साक्षादिति साक्षात् एव दीक्षा तपसि इति दीक्षा तपसि अवेति रुन्धेते तीर्थे साधि तीर्थे हि ते तां प्रेति अवेशयन् तीर्थे साधि तीर्थम् एव समानानां भवति अपः स्नाति अन्तरतः एव मेध्यः भवति वाससा दीक्षयति सौम्यं वै सौमं देवतया सोमं एकः देवताम् उपेति दीक्षते सोमस्य तनोः अशीतरवं मे पाहि इति आह स्वाम् एव देवता उपेति अथो इति आजितमित्याजितम् एव एतां यदि शास्ते अग्नेः दोषाधानमिति दोष आधानं वायोः वातपानमिति वातापानं पुषणां निभिः कोणधीनां प्रघातकिति प्राघातः आदित्यानां प्राचीनदानैरि प्राचीनदानः विश्वेषां देवानाम् ओतोः नक्षत्राणाम् अधिकाशाः तदेवै एतदे सर्वदेवत्यमिति सर्वा देवत्यं यते वासः यते वाससा दीक्षयति सर्वाभिः येनं देवताभिः दीक्षयति बहिः प्राण इति बहिः प्राणः वै मनुष्यः तस्य असरां प्राणकिति प्राणः अस्नाति प्राण इति सा प्राणः एव दीक्षितेः आजितः भवति यावान् एव अस्य प्राण इति प्राणः तेन सह मेधम् उपेति तं देवानाम् अस्तु पितॄणां निष्पक्वमिति पक्वं मनुष्याणां तदेव एतदे सर्वदेवत्यमिति सर्वा देवत्यं यदेनवनीतमितिनवानीतं यदेनवनीतेन दिनवानीतेनाभ्यङ्गैत्यभिअङ्गे सर्वाः एव देवताः प्रीणाति प्रच्युतगिति प्राच्युतः वै एषः अस्माद् लोकाद् गतं देवलोकमिति देवलोकः दीक्षिता अन्तरा इव नवनीतमिति नवानीतं तस्मात् नवनीतेनेति नवानीतेन अभेदे अङ्गे अनुलोममित्यनुलोमं यदुषां व्यावृत्या इति वि आवृत्ते इन्द्रः वृत्ताम् अहन्नेतस्य गणीनिका परेति अपतते तदे आञ्जनमित्या आञ्जनम् अभवते यदे आङ्गैत्या अङ्गे चक्षुः एव भ्रातृव्यस्य वृन्देः दक्षिणां पूर्वं यदि अङ्गेः सौम्यं हि
पूर्वं मनुष्याः अंजदैत्या अंजते नानीति धावते नीति वाहि मनुष्याः धावन्ते पंचकृतः यदि अन्ते पंचाक्षरेति पंचाक्षराः पंक्तिः पाङ्गः यज्ञः यज्ञम् एव वेदे रन्धे परिमितमिति परिमितम् येति अन्ते अपरिमितमित्यपरिमितम् हे मनुष्याः अंजतगित्या अंजते सतोलयेति सतोलयाः येति अन्ते अपतोलयेत्यपतोलयाः हि मनुष्याः अंजतगित्या अंजते व्यावृत्या इति वि आवृत्ययते अपतोलयेत्यपतोलयाः अंजितेत्या अंजिता वज्रः इव स्यात् सतोलयेति सतोलयाः येति अंके मित्रत्वायेति मित्रत्वाय इन्द्रः वृत्रम् अहन्नसः अपः अभीति अम्रिकतासां यद् मेध्यं यज्ञयं तदेवमिति स देवमुः आसीत् तद् अप उदिति अक्रामते दर्भाः भवन् यत् दर्भपुञ्जीलेति दर्भापुञ्जीलैः अवयतेयाः एव मेध्याः यज्ञयाः तदेवानि सा देवाः अपहताभिः एव जनं पवयति द्वाभ्यां पवयति अहोरात्राभ्यामित्यात्राभ्याम् एव जनं पवयति त्रिभिः पवयति यः इमे लोकाः येभिः एव जनं लोकैः पवयति पञ्चभिरिति पञ्चभिः पवयति पञ्चाक्षरेति पञ्च अक्षराः पङ्क्तिः पाङ्क्तः यज्ञाय एव येनं पवयति षड्भिरिति षड्भिः पवयति षड्वै ऋतवः ऋतभिरितोभिः एव येनं पवयति सप्तभिरिति सप्तभिः पवयति सप्त छन्दागंसे चन्द्राभिरिति छन्दःभिः एव येनं पवयति नवभिरिति नवभिः पवयति नव वै पुरुषे प्राणानिति प्राणाः सप्राणमिति सा प्राणम् एव येनं पवयति एकविंशत्येकविंशत्याः पवयति दशात्याः अङ्गुलयः दशावत्याः आत्मा एकविंशत्येकविंशः एव पुरुषः तम् अपरिवर्गमित्यपरिवर्गम् चित्पतिरिति चित्पतिः त्वाः पुनातो इति पुनः वै चित्पतिरिति चित्पतिः मनसा एव येनं पवयति वाक्पतिरिति वाक्पतिः त्वाः पुनातो इति आह वाचा एव येनं पवयति देवः त्वाः सविता पुनातो इति आह सवित्रप्रसूत इति सवित्रे प्रसूतः एव येनं पवयति तस्य पवित्रपद इति पवित्रपदेः पवित्रेण यस्मैकम् पुने तत् शकेयम् इति आहादिरमित्यादिरम् एव यदाम् इति शास्ते यावन्तः वै देवाः यज्ञाय अपुनता ते एव अभवन् यः एवं विद्वान् यज्ञाय पुनीते भवति एव बहिः भवयित्वा अन्तः प्रेति पादकति मनुष्यलोकैति मनुष्यलोके एव भवयित्वा भूतं देवलोकमिति देवलोकं प्रेति नगति अधीक्षितः एकया आहुत्येत्याहुत्याः इति आहो ध्रुवेण चतस्रः जुहोति दीक्षितत्वायेति दीक्षिता सुचा पंचमीं पंचाक्षरेति पंच अक्षरा पाणिः पाङ्गः यज्ञः यज्ञम् एव अवेति रुन्धे इति प्रायुजे अग्नये स्वाहा इति आहुत्येत्याहुत्याः हि पुरुषः यज्ञम् अभिति प्रयुङ्क्ते इति प्रायुङ्क्ते इति मेधाये मनसे अग्नये स्वाहा इति मेधया हि मनसा
पुरुषः यज्ञम् अभिगच्छतीत्यभिगच्छति सरस्वत्यै पूर्णे अग्नये स्वाहा इति आहावाके वै सरस्वती पृथिवी पूषा वाचा एव पृथिव्या यज्ञम् एति जमते आवः देवेः बृहदेः विश्वसम्भव इति विश्वासम्भवः इति आहायाः वै वर्षाः ताः आवः देवेः बृहदेः विश्वसम्भव इति विश्वासम्भवः एतदेजो न ब्रूयात् दिव्याः आपः अशान्ताः इमम् लोकम् यदि गच्छेयुः आपः देवेः बृहदेः विश्वसम्भव इति विश्वासम्भवः इति आह अस्मै एव येनाः लोकाय समयति तस्मात् शान्ताः इमम् लोकम् यदि गच्छन्ति द्यावा पृथिवी इति द्यावा पृथिवी इति आह द्यावा पृथिव्योरिति द्यावा पृथिव्यो हि यज्ञारो अन्तरिक्षम् इति आह अन्तरिक्षे हि यज्ञाः बृहस्पतिनः हविषा वृधातु इति आह ब्रह्मा वै देवानां बृहस्पतिः ब्रह्मणा एव अस्मै यज्ञम् अवेति रन्धे यत् ब्रूयात् विधेः इति यज्ञस्थानमिति यज्ञस्थानं रक्षेत् वृधातु इति आह यज्ञस्थानमिति यज्ञस्थानम् एव परेति वृणक्ते प्रजापतिरिति प्रजापतिः असृजता अस्मात् सृष्टः पराङ्गे ऐते सा प्रेति यजोः अवलीनात् प्रेति सा मातां ऋगे उदिति अयच्छते यते ऋगे उदयच्छति च्युत अयच्छते अवग्रहणस्येत्योते ग्रहणस्य अवग्रहणत्वमित्योद्ग्रहणत्वं ऋचायोः यज्ञस्य उद्यत्य इत्युतो यते अनुष्टुवित् नोस्तव छन्नधाम् उदिति अयच्छते इति आहुः तस्मात् अनुष्टुभाजु अनुष्टुभेत्यनुष्टुभाहोति यज्ञस्य उद्यत्य इत्यतो यत्ते द्वादशावात्सबन्धानीति वात्सबन्धानि उदिति अयच्छन्नेति आहुः तस्मात् द्वादशभिरिति द्वादशाभिः वात्सबन्धविद इति वात्सबन्धविदः सा वै येषा ऋग अनुष्टुगित्य नोस्तुग वाग् अनुष्टुगित्य नोस्तुग यदे एतया ऋचा दीक्षयति वाचा एव येनम् सर्वया दीक्षयति विश्वे देवस्य नेतुः इति आह सावित्री एतेनामर्तः नेता सख्याम् इति आह पितृदेवत्येति पितृदेवत्या एतेन विश्वे राजः इषुध्यसि इति आह वैश्वदेवी इति वैश्वादेवी प्रणीता पुष्यते इति आह पौष्णी एतेन सा वै एषा ऋगे सर्वदेवत्येति सर्वदेवत्या आयते एतया ऋचा दीक्षयति सर्वाभिः एव येनं देवताभिः दीक्षयति सप्ताक्षरमिति सप्ताक्षरम् प्रथमं पदम् अष्टाक्षराणि इत्यष्टा अक्षराणि त्रीणि यानि त्रीणि तानि अष्टौ उपेदीयन्ति यानि चत्वारि तानि अष्टौ यदे अष्टाक्षरे दष्टा अक्षराः तेन गायत्री यदे एकादशाक्षरेत्येकादश अक्षराः तेन दृष्टवे यदे द्वादशाक्षरे द्वादश अक्षराः तेन जगति सा वै एषा ऋगे सर्वाणि छन्दागंसे एतया ऋचा दीक्षयति सर्वेभिः छन्दाभिर्छन्दाभिदीक्षयति सप्त अक्षरं प्रथमं पदं सप्तपदेति सप्तादि बसवः चक्वरि पशून् एव अवेति एकस्मात् अक्षरात् अनाहतं प्रथमं पदं तस्मात् यत् वाचः अनाहतं
तदेव मनुष्याः वेदे जीवन्ति पूर्णया पूर्णः इव हि प्रजापतिरिति प्रजापतिः प्रजापतिरिति प्रजापतेः आप्तेज्ञो नयेतिनि ऊनया आजुहोति न्योनादितिनि ऊनातेः प्रजापतिरिति प्रजापतिः प्रजा इति प्रजाः असृजत प्रजानामिति प्रजानां सृष्ट्यै सामे इत्रिक् सामे वै देवेभ्यः यज्ञाय अधिष्ठवाने इति कृष्णः रूपं कृत्वा वक्रम्येत्य वक्रम्य अधिष्ठतां ते इति अमन्यन्त यं वै इमे इति उपावर्ष्यत इत्युप आवर्ष्यतः ఓం నమో భగవత్యై పద్మకాసారమధ్యగతాయై నమో నమః. అదిగో అందమైనటువంటి మంత్రమూర్తి మాతృదేవి పద్మావతి వధూవర పూజాత్మకమైనటువంటి విశేషంతో చక్కగా తాము ఆ వధూవర పూజాత్మకమైనటువంటి లక్ష్మీనారాయణ పూజా విశేషాన్ని చక్కగా స్వీకరిస్తూ ఉన్నారు. శ్రీ లక్ష్మీ కళ్యాణి కమలా కమలాలయా పద్మా మామకచేతస్సద్మని హృత్పద్మే వసతు విష్ణునా సాకం. అమ్మా, కళ్యాణాన్ని నిర్వహించుకుంటున్నటువంటి కళ్యాణ దేవత కమలాలయ కమలా, అమ్మ నిరంతరం మా యొక్క హృత్పద్మంలో నివసిస్తూ ఆ విష్ణుదేవుడితో సహా కలిసి మమ్మల్ని అనుగ్రహించి ఆ భగవంతుడైనటువంటి సగుణ సాకార రూపుడుగా నీ యొక్క హస్తపద్మాన్ని అందుకునేటువంటి ఆ సప్తగిరి సుందరుని యొక్క అనుగ్రహం మాకు కలిగేటట్లుగా అనుగ్రహించవా అమ్మా, ఆశీర్వదించవా అని ప్రార్థిస్తారు. 4 విధాలైనటువంటి స్వరూపాలతో అమ్మవారు వాగ్రూపిణిగా ఇక్కడ ఉన్నదని చక్కగా శాస్త్రం తెలియజేస్తుంది. అదిగో అటువంటి మాతృమూర్తి మంగళతూర్య నాదాలతో చక్కగా స్వీకరిస్తూ ఆ భగవతి విశ్వాన్ని అనుగ్రహిస్తూ ఉన్నారు. కళ్యాణ సమయంలో కళ్యాణ ఆశీస్సులను. లక్ష్మీరమణ గోవింద గో. ఓం ऋक्षामे इत्रिके सामे वै देवेभ्यः यज्ञाय अधिष्ठमाने इति कृष्णः रूपं कृत्वा वक्रम्येत्य वक्रम्य अधिष्ठतां ते अमन्यन्ता यतरा देवै इयम् उपावर्षतीत्युप आवर्षति सः इदं भविष्यति इति ते इति उपेति अमन्त्रयन्ता ते इति अहोरात्रयोरित्यः रात्रयोः महिमानम् अपनिधायेत्यपनिधाय देवान् उपावर्तेतामित्युप आवर्तेतां येषः वै ऋचः वर्णः यते शुक्लं कृष्णाजिनस्येति कृष्णा अजिनस्य येषः साम्नः यत् कृष्णं यत् कृष्णं वृक्षामयोरित्रिक् सामयोः इति वृक्षामे इत्रिक् सामे एव अवेति रुन्धे एषः वै अह्नः वर्णः यत् शुक्लं कृष्णाजिनस्येति कृष्णाजिनस्य एषः रात्र्याः यत् कृष्णं तत्र न्यक्तमिति अक्तं तत् एव अवेति रुन्धेः कृष्णा अजिनेन दीक्षयति ब्रह्मणः वै एतत् रूपं यत् कृष्णाजिनमिति कृष्णाजिनं ब्रह्मणा एव येन दीक्षयति इमां धियं शिक्षमाणस्य देव इति आह कथा गतिरिति यजोः देवा जेटते गर्भः वै एषः यत् दीक्षितः
अल्पं वासः वेति ऊर्नुतेः तस्मात् गर्भाः प्रावृताः जायन्ते न पुरा सोमस्य प्रजात् अपेति ऊर्न्विता यत् पुरा सोमस्य क्रयात् अपोन्विते च ऊर्न्विता गर्भाः प्रजानामिति प्राजानाः परा पादुका इति परा पादुकाः स्युः क्रीते सोमे अपेति ऊर्नुतेः जायते एव तत् अधो इति यथा आवसीयागं सम्प्रत्यवोर्नुत इति प्रति अपौर्नुते तादृगे एव तत् अङ्गिरसः स्वर्गमिति सुहागं लोकान्वयन्तः वीति अभजन्ता तथा यत् अत्यशिष्यते यति अशिष्यता ते सराः अभवन् ओर्गे वै सराः यत् शरमयेति शरामये मेखला भवति ऊर्जम् एव अवेति रुन्धे मध्यतः समिति नक्ष्यति मध्यतः एव अस्मैः ऊर्जम् दधाति तस्मात् मध्यतः ऊर्जा भुञ्जते ऊर्ध्वं वै पुरुषस्य नाभ्यै मेध्यम् अवाचीनम् अवेध्यम् यत् मध्यतः सन्नक्ष्यति संनक्ष्यति मेध्यम् च एव अस्य अमेध्यम् च व्यावर्तयति दिवि आवर्तयति इन्द्रः वृत्ताय वज्रम् प्रेति सः त्रेधावीति अभवत् स्याः तृतीयां रथः तृतीयां योगः ये अन्तःसरा इत्यन्तः सराः अशीर्यन्तः ते सराः अभवन् तत् सराणां सरत्वमिति सरात्वं वज्रः वै सराः क्षुत् खलु वै मनुष्यस्य भ्रातृव्यः यत् सरमजीति सरामजी मेखला भवति वज्रेण एव साक्षादिति साक्षात् क्षुधं भ्रातृव्यं मध्यतः वेति हते त्रिवर्तते त्रिवर्ते भवति त्रिवर्तते त्रिवर्ते वै प्राण इति प्राणः त्रिवर्तमिति त्रिवर्तं एव प्राणमिति प्राणम् मध्यतः यजमाने ददाति पृथ्वी भवति रज्जूनां यावृत्या इति आवृत्ति मेखलया यजमानं दीक्षयति योक्तेन पत्नीं मिथुनत्वायेति मिथुनात्वाय यज्ञः दक्षिणाम् अभीति अध्यायते ताः तां समिति अभवत् तत् इन्द्रः अजायत सः अमन्यता यः वै जनिष्यते सः इदं भविष्यति इति तां प्रेति अविजते तस्याः इन्द्रः एव अजायत सः अमन्यता यः वै इतः परः जनिष्यते सः इदं भविष्यति इति तस्याः अनुमृश्येत्यनुमृश्य योनिं येति अच्छिनते सा सूतवसेति सूतवसा अभवत् तत् सूतवसाया इति सूतवसायै जन्मातां हस्ते नीति अवेष्टयता तां मृगेषु नीति अजधाते सा कृष्णविशानेति कृष्णविशाना अभवत् इन्द्रस्य योनिः असीमा माहिगंसिः इति कृष्णविशानामिति कृष्णविशानां प्रेति अस्यति स योनिमिति सा योनिं एव यज्ञं करोति स योनिमिति सा योनिं दक्षिणां स योनिमिति सा योनिम् इन्द्रं स योनित्वायेति स योनित्वाय कृष्यैत्वा सुरस्याय इति सुसस्यायै इति आह तस्मात् अकृष्टवच्या इत्यकृष्टवच्याः ओषधयः वच्यन्ते सुविप्पलाभ्यः इति सुविप्पलाभ्यः त्वाः ओषधेभ्य इत्योषधेभ्यः इति आह तस्मात् ओषधयः फलं गृह्णन्ति यत् हस्तेन खण्डोयेत वामनं भावुका इति वामनं भावुकाः प्रजा इति प्राजाः स्युः यत् स्मयेत नग्नं भावुका इति नग्नं भावुकाः कृष्णविषाणयेति कृष्णविषाणया खण्डोयते अभिगृह्येत्यभिगृह्य स्मयते प्रजानामिति प्राजानां गोपीठाय न पुरा दक्षिणाभ्यः कृष्णविषाणामिति कृष्णविषाणाम् अवेति यत् पुरा दक्षिणाभ्यः नेतोः कृष्णविषाण
कृष्णामिति कृष्णाम् अवसुतेदिच्च वासुतेति योनिः प्रजानामिति प्राजानाम् परापादुकेति परापादुका स्यात् नीतासु दक्षिणासु चात्पाले कृष्णविषाणामिति कृष्णाविधानाम् प्रेते अस्यति योनिः वै यज्ञस्य चात्वालं योनिः कृष्णविषाणेति कृष्णाविषाणाय योनौ येवायोनिम् दधाति यज्ञस्य स योनित्वायेति स योनि त्वाया वाक् वै देवेभ्यः अपेति अक्रामते यज्ञाय अतिष्ठमाना सा वनस्पतीन् प्रेति सा एषा वाक् वनस्पतिषु वदति या तूनवे या वीणायां यत् दीक्षितदण्डमिति दीक्षितदण्डं प्रयच्छतीति प्रयच्छति वाचं ये वा अवेति रुन्धे औदुम्बरः ऊर्गे वै उदुम्बरः ऊर्जं ये वा अवेति रुन्धे मुखेन संमित इति संमितः भवति मुखतः एव अस्मै ऊर्जं दधाति तस्मात् मुखतः ऊर्जा भुञ्जते गृहे सोमे मैत्रा वरुणायेति मैत्रा वरुणाय दण्डं प्रेति यच्छति मैत्रा वरुण इति मैत्रा वरुणः हि पुरस्तात् ऋत्विग्भ्यः वाचं विभजतीति विभजति तां पृथ्व्याः यजमाने प्रतीति स्थापयन्ति स्वाहा यज्ञं मनसा इति आह मनसा हि पुरुषः यज्ञम् अभिगच्छति स्वाहा द्यावा पृथिवीभ्यामिति द्यावा पृथिवीभ्यामिति आह द्यावा पृथिव्यामिति द्यावा पृथिव्या यज्ञः स्वाहा अंतरिक्षात् इति आह अंतरिक्षे हि यज्ञः स्वाहा यज्ञं वातात् येति रभे इति आह अयं वावायः भवते सः यज्ञः त एव साक्षादिति साक्षात् रभते मुष्टीति करोति वाचं यच्छति यज्ञस्य धृत्यै अदि ॐ नमो भगवत्यै माङ्गल्यस्वरूपायै नमो नमः तत्सदोम् इति श्रीमिति पदैः तत्सदोम् श्रीमिति पदैः चतुर्भिः चतुरागमैः చతుర్ముఖస్తుతా మహ్యం ఇందిరేష్టం ప్రయచ్చతు. అమ్మా ఓం శ్రీయై నమః అని అమ్మవారి యొక్క నామధేయం. ఓం శ్రీం అని బీజాక్షరాలు 2 అక్షరాలతో కూడా అమ్మవారు తెలియబడతారు. ఎవరైతే 4 విధాలైనటువంటి శబ్దరూపాలతో కిందికి దిగి వస్తున్నారో ఏమంటే వాగ్రూపంగా ఉన్నటువంటి అమ్మ వైఖరి రూపంగా ఇక్కడ ప్రపంచ రూపంగా కనబడుతోంది. అందుకనే పరా పశ్యంతి మధ్యమ వైఖరి అని 4 విధాలైన రూపాలతో అమ్మవారు సమస్త పరివ్యాప్తమైనటువంటి పరమాత్మ నుంచి తన యొక్క స్వరూపుడైనటువంటి పరమాత్మ నుంచి ఆమె వ్యక్తమవుతుంది. కాబట్టి చతుర్భిః చతురాగమైః 4 విధాలుగా కిందికి దిగొస్తోందంట. అందుకనే పరావాక్ పశ్యంతి వాక్ మధ్యమా వాక్ వైఖరి వాక్ అని ఈ ప్రపంచం అమ్మవారి యొక్క ఈ సమస్త ప్రపంచము అమ్మవారి యొక్క వైఖరి వాక్ అనేటువంటి దాని యొక్క రూపం. వాక్ అంటే శబ్దం అని అర్థం. ఏమంటే ఎలాగైతే శబ్దం ద్వారా బిగ్ బ్యాంగ్ థియరీ అని చెబుతాం చక్కగా వైజ్ఞానిక శాస్త్రంలో విజ్ఞాన శాస్త్రంలో శబ్దం ద్వారా మాత్రమే ఒక పెద్ద ప్రేలుడు ఏర్పడిందంట. ఆ ప్రేలుడు ద్వారా ఏర్పడినటువంటి దాని యొక్క విన్యాసమే ఈనాడు మనం చూస్తున్నటువంటి విశ్వం అనేటువంటి విశేషాన్ని తెలియజేస్తారు విజ్ఞాన శాస్త్రవేత్తలు. దాంట్లో పెద్ద శబ్దంతో ఏర్పడిన ప్రేలుడు ఆధారమని చెప్పి దాని యొక్క విస్తారం
ఆ విన్యాసం, ఆ వివరణ, అది ఈనాడు మనం చూస్తున్నటువంటి అనేక రకాలైనటువంటి ఖగోళాలు, నెబ్యులాలు, నక్షత్రాలతో, గ్రహాలతో కూడినటువంటిది. దానిలో భూమి కూడా ఒకటి. అటువంటి దానిలో చతుర్భి చతురాగమై, 4 విధాలైన దాంట్లో ఈ కనబడుతున్న విశ్వమంతా వైఖరి వాక్ అంటారు. అందుకనే శబ్దం ఆమె, అర్థం ఆయన. ప్రపంచమంతా శబ్దస్వరూపంగా అమ్మవారి యొక్క ఆకారమైతే దాన్ని వివరించే అర్థం అయ్యవారు. అటువంటి తల్లి అమ్మా మాకు సుఖాన్ని ప్రసాదించమని ప్రార్థిస్తాను. అదిగో పద్మావతీ రమణ గోవింద గోవింద. సంజ్ఞానం విజ్ఞానం ప్రజ్ఞానం జానదభిజానద్ సంకల్పమానం ప్రకల్పమానముపకల్పమానముపకల్ప్యం క్లుప్తం శ్రేయోవశీయ ఆయత్ సంభూతం భూతం చిత్రకేతు ప్రభానాభాన్ సంభాన్ జ్యోతిష్మాగస్తేజస్వానాథపక్షస్తవన్నభితవన్నే రోచనోరోచమానశోభనశోభమాన కళ్యాణః.
కళ్యాణ వేదిగామతి నుండి ओम हि एषः सन्नमत्येषु त्वं यज्ञेषु ईद्यः इति आहायतां हि यज्ञेषु ईडते अपेति वै दीक्षिता ते सुषुप्णः इन्द्रियं देवताः क्रामन्ति विश्वे देवाः अभिति मां येति अववर्त्रन् इति आह इन्द्रियेण देवायेनं देवताभिः यति यत् एतत् जुहुना ब्रूजात् जावतः एव पशून् अभिधि दीक्षे दादावन्तः अस्या पशवः स्युः रास्व इयते सोमायेति भूयः फला इति आह अपरिमिता नित्यपरिमिताने एव पशून् अवेति रुन्धेः चन्द्रम् असि मम भोगाय भव इति आह यथा देवतमिति यथा देवतं देवायेनः प्रतीति गृह्णाति वायवे त्वा वरुणाय वायवे स्वाहा वरुणाय स्वाहा इति वरुणाय त्वा इति यत् एवं एताः न अनुदिशेदित्यनुदिशेत् अयथा देवतमित्ययथा देवतं दक्षिणाः गमयेत् देवताभ्यः एति पृच्छति
ఏతి దేవతాభ్యః వృశ్చేత యత్ ఏవం ఏతాః అనుదిశतीत्यनुदिशति యథా దేవతమితి యథా దేవతం ఏవ దక్షిణాః గమయతి న దేవతాభ్యః ఏతి పూర్ణాహుతిముత్తమాం జుహోతి సర్వం వై పూర్ణాహుతిః సర్వమేవాప్నోతి అథో ఇయం వై పూర్ణాహుతిః अस्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा మంగా వచ్చెను అలమేలు మంగా చేది విడీలు పూని బంగారు చేది విడీలు పూని శృంగారవతులు వేవేలో రాగా బంగారు చేది విడీలు పూని శృంగారవతులు వేవేలో రాగా రంగైన విల్జామరలు వీవా రంగైన విల్జామరలు వీవా మాంగళ్యలీల సొంపగు జవరాలు మాంగళ్యలీల సొంపగు జవరాలు వచ్చెను అలమేలు మంగా ఈ పచ్చల కడియాల పణతి చలంగా వచ్చెను అలమేలు మంగా పలుకుల తేనియలోలుకా పలుకుల తేనియలోలుకా చెంత చిలుకలు కలకల పలుకా పలుకుల తేనియలోలుకా చెంత చిలుకలు కలకల పలుకా ప్రబల గెలుపు పావలు ముద్దుగులుక మీటి కలికి చూపుల మొనలు తడుకని చిలుక వచ్చెను అలమేలు మంగా ప్రబల గెలుపు పావలు ముద్దుగులుక మీటి కలికి చూపుల మొనలు తడుకని చిలుక వచ్చెను అలమేలు మంగా ఈ పచ్చల కడియాల పణతి చలంగా వచ్చెను అలమేలు
ఓ